श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् अष्टचत्वारिंशः सर्गः। सीतया निन्दितो रावणः पुनः स्वकुलसपत् प्रशंसापूर्वकं रामे दोषमारोप्य स्वांगीकारं प्रार्थयते। प्राप्तक्रोधा सीता तं विनिन्द्य एवं बुद्धिस्ते विनाशहेतुरस्तच्चेत्यापीतामृतोऽपि समूलं विनङ्क्ष्यसि याक्रोशति। एवं ब्रुवत्यां सीतायां संरब्धः परशं वचः ललाटे ब्रुकुटीं कृत्वा रावणः प्रत्युवाचः भ्राता वैश्वरनस्याहं सापत्नो वरवर्णिनी रावणो नाम भद्रं ते दशग्रीवः प्रतापवान् यस्य देवा स गन्धर्वा पिशाचपदगोरगाः विद्रवन्ति सदा भीता मृत्योरिव सदा प्रजा प्रजाः येन वै श्रवणो भ्राता वै मात्रा कारणान्तरे द्वन्द्वमासादितः क्रोधाद् रणे विक्रम्य निर्जितः मद्भ्यातः परित्यज्य स्वमधिष्ठान मृद्धिमत् कैलासं पर्वतश्रेष्ठम् अध्यास्ते नरवाहनः यस्य तत् पुष्पकं नाम विमानं कामगं शुभं वीर्यादावर्जितं भद्रे येन यामि विहायसं मम सञ्जातरोषस्य मुखं दृष्ट्वैव मैथिली विद्रवन्ति परित्रस्ता सुरा शक्रपुरोगमाः यत्र निष्ठाम्यहं तत्र मारुतो वाति शङ्कितः तीव्रांशु शिशिरांशुश्च भयात् सम्पद्यते दिवि निष्कम्पपत्रातरवो नद्यश्च स्तिमिदोतकाः भवन्ति यत्र तत्राहं तिष्ठामि च चरामि च मम पारे समुद्रस्य लङ्का नाम पुरी शुभा सम्पूर्णा राक्षसैर्घोरैर्यतेन्द्र यतेन्द्रस्याम रावती प्राकारेण परिक्षिप्ता पाण्डुरेण विराजिता हेमकक्ष्या पुरी रम्या वैदूर्यमयतोरणा यश्वरथ संबादा तूर्यनाद विनादिता सर्वकाम फलै वृक्षै संकुलोद्यान भूषिता तत्र त्वं वसहि सीते राजपुत्री मया सह न स्मरिष्यसि नारीणां मानुषीणां मनस्विनी भुञ्जानां मानुषान् भोगान् दिव्यांश वरवर्णिने न स्मरिष्यसि रामस्य मानुषस्य गतायुपः तापयित्वा प्रियं पुत्रं राज्ये दशरथो नृपः मन्दवीर्यस्ततां ज्येष्ठः सुतः प्रस्थापितो वनं तेन किं भ्रष्टुराज्येन रामेण गतचेतसा करिष्यसि विशालाक्षि तापं तापसेन तपस्विना रक्ष राक्षस भर्तारं कामय स्वयमागतं न मन्मतः शराविष्टं प्रत्याख्यातुं त्वमर्हसि प्रत्याख्याय हि मां भीरु पश्चातापं गमिष्यसि चरणेनाभिहत्येव सुवर्षी अङ्गुल्यान समो रामो मम युद्धेन समानुषः तव भाग्येन सम्प्राप्तं भजस्व वरवर्णिनि एवमुक्ता तु वैदेही क्रुद्धा संरक्तलोचना अब्रवीत् परशं वाक्यं रहिते राक्षसाधिपं कथं वैश्रवणं देवं सर्वदेवमन नमस्कृतं भ्रातरं व्यपदिश्य त्वं अशुभं कर्तुम् इच्छसि
अवश्यं विनशिष्यन्ति सर्वे रावण राक्षसाः येषां त्वं कर्कशो राजा दुर्बुद्धिरजितेन्द्रियः आप अपहृत्य शुचीं भार्यां शक्यामिन्द्रस्य जीवितुं नहि रामस्य भार्यां माम् आनीय स्वस्तिमान् भवेत् जीवे चिरं वज्रधरस्य पश्चाच्छवीं प्रदृश्य प्राप्तिरूपरूपां मादृशीं राक्षस दर्शयित्वा पीतामृतस्यापि तवास्ति मोक्षः इत्याशे श्रीमद् रामायणे वाल्मीकिव्ये आदिकाव्ये अरण्यकाण्डे अष्टचत्वारिंशः सर्गः।